ॐ श्री गणेशाय नमः। अथ श्री शनिस्तोत्रम्। कोणोऽन्तकोराद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मांसगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद्गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिज्ञजुहुसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। श्रीराहुस्तोत्र। शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजगेशस्तीक्ष्णदंष्ट्रः क्रूरकर्माग्रहाधिपः। द्वादशैतानि नामानि नित्यं यो नियतः पठेत् जप्त्वा तु प्रतिमां रम्यां सीसजां माससुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूज्य यतनतः विधिना वह्निमादाय दूर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुया द्यावदष्टोत्तरं शतम्। हुत्वैवं भक्ति। शक्तिमान् राहुं प्रार्थयेद्ग्रहनायकं सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहो करालवदन रविचन्द्रभयङ्कर तमोरूपनमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन वरदायक गरलातिगरलास्या गदान् मे नाशयाखिलान्। स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे। इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान्न जायते भीतिः महारोगस्य का कथा। सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतं मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान्। सर्वे ग्रहा विषमगः सुरति प्रसन्ना। श्रीकेतुस्तोत्रम्। गौतम उवाच। मुनीन्द्रसूततत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमम्। सूत उवाच। शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोऽष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ। नाम द्वादशकं स्तोत्रं केतोरेतनमहात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुक्कध्यान्ये विलिखेत् षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखेच्च विधानतः। नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः। स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रितं शान्तं पूजयित्वा कुटुम्बिनं। केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात्तस्य सौख्यदः। वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः। मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचिद् भयं भवेत्। कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मांसगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद्गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिज्ञजुहुसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। श्रीराहुस्तोत्र। शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजगेशस्तीक्ष्णदंष्ट्रः क्रूरकर्माग्रहाधिपः। द्वादशैतानि नामानि नित्यं यो नियतः पठेत् जप्त्वा तु प्रतिमां रम्यां सीसजां माससुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूज्य यतनतः। विधिना वह्निमादाय दूर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुया द्यावदष्टोत्तरं शतम्। हुत्वैवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकं सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहो करालवदन रविचन्द्रभयङ्कर तमोरूपनमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुतसूर्यारि सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन वरदायक गरलातिगरलास्य गदान् मे नाशयाखिलान्। स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे। इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान्न जायते भीतिः महारोगस्य का कथा। सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतम् मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान्। सर्वे ग्रहा विषमगः सुरति प्रसन्ना। श्रीकेतुस्तोत्र। गौतम उवाच। मुनीन्द्रसूततत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमम्। सूत उवाच। शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोऽष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ। नाम द्वादशकं स्तोत्रं केतोरेतनमहात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुक्कध्यान्ये विलिखेत् षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखेच्च विधानतः। नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः। स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रितं शान्तं पूजयित्वा कुटुम्बिनं। केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्त। यत्रातारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात्तस्य सौख्यदः। वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः। मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः। तेषां केतुप्रसादेन न कदाचिद् भयं भवेत्। कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः। नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च। पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः। पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि। पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मांसगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा। प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां। यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात्। गृहाद्गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी। एकस्त्रिधारिज्ञजुहुसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रः पशुबान्धवैश्च। पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। श्रीराहुस्तोत्र। शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम्। आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः। सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली। भुजगेशस्तीक्ष्णदंष्ट्रः क्रूरकर्माग्रहाधिपः। द्वादशैतानि नामानि नित्यं यो नियतः पठेत्। जप्त्वा तु प्रतिमां रम्यां सीसजां माससुस्थितां। नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूज्य यतनतः विधिना वह्निमादाय दूर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुया द्यावदष्टोत्तरं शतम्। हुत्वैवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकं सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहो करालवदन रविचन्द्रभयङ्कर तमोरूपनमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुतसूर्यारि सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन वरदायक गरलातिगरलास्या गदान्मे नाशयाखिलान्। स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे। इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान्न जायते भीतिः महारोगस्य का कथा। सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतम् मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान्। सर्वे ग्रहा विषमगः सुरति प्रसन्ना। श्रीकेतुस्तोत्रम्। गौतम उवाच। मुनीन्द्रसूततत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमम्। सूत उवाच। शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोऽष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ। नाम द्वादशकं स्तोत्रं केतोरेतनमहात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुक्कध्यान्ये विलिखेत् षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखेच्च विधानतः। नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः। स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रितं शान्तं पूजयित्वा कुटुम्बिनम्। केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात्तस्य सौख्यदः। वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः। मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचिद् भयं भवेत्। कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः। नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मांसगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात्। गृहाद्गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी। एकस्त्रिधारिज्ञजुहुसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। श्रीराहुस्तोत्र। शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम्। आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहुः सूर्यरिपुश्चैव विषज्वाली भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बली भुजगेशस्तीक्ष्णदंष्ट्रः क्रूरकर्माग्रहाधिपः। द्वादशैतानि नामानि नित्यं नित्यं यो नियतः पठेत् जप्त्वा तु प्रतिमां रम्यां सीसजां माससुस्थितां नीलैर्गन्धाक्षतैः पुष्पैः भक्त्या सम्पूज्य यतनतः विधिना वह्निमादाय दूर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुया द्यावदष्टोत्तरं शतम्। हुत्वैवं भक्तिमान् राहुं प्रार्थयेद्ग्रहनायकं सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहो करालवदन रविचन्द्रभयङ्कर तमोरूपनमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुतसूर्यारि सिद्धगन्धर्वपूजित सिंहवाहनमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन वरदायक गरलातिगरलास्य गदान् मे नाशयाखिलान्। स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे। इति सम्प्रार्थितो राहुः दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान्न जायते भीतिः महारोगस्य का कथा। सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतम् मर्त्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान्। सर्वे ग्रहा विषमगः सुरति प्रसन्नाः। श्रीकेतुस्तोत्रम्। गौतम उवाच मुनीन्द्रसूततत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतोः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोऽष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ। नाम द्वादशकं स्तोत्रं केतोरेतनमहात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुक्कध्यान्ये विलिखेत् षट्कोणं मण्डलं शुभम् पद्ममष्टदलं तत्र विलिखेच्च विधानतः। नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः। स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रितं शान्तं पूजयित्वा कुटुम्बिनं। केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात्तस्य सौख्यदः। वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः। मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचिद् भयं भवेत्।